हरिओम। आज हम लोग असाध्य रोग निवारक मंत्र का जप करने जा रहे हैं। इसका जप करने से हमारे असाध्य रोग समाप्त हो जाते हैं। भगवान से प्रार्थना करें और उनके समक्ष बैठकर इस मंत्र का 108 बार जप करें। आपकी जो बीमारियां होंगी वो सभी नष्ट हो जाएंगी और आप अपने ओर से दूसरे उपाय जो कर रहे हैं वो तो करते ही रहिए। तो आइए जप शुरू करते हैं। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानंत गोविंद नामोच्चारण भेषजात्
नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्
अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात्
नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम्
अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम्। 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 अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति
सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलः रोगाः सत्यं सत्यं वदाम्यहम्।